सर्वाभिरो यद्यत् कर्म करोमि तत्परपिता। लक्ष्मीनारायण, नमः, सर्गाय नमः, ॐ सुमुखाय नमः, ॐ शराय नमः, सर्वायुधाय नमः, ॐ सहाय नमः, ॐ निवेदनाय नमः, ॐ सुखाजाताय नमः, ॐ सुगन्धाराय नमः, ॐ महाधनुषे नमः, ॐ भगवते गन्धपालिने नमः, ॐ सर्वकर्मणामुत्थानाय नमः, ॐ उत्थानाय बहुलाय वायवे नमः, ॐ सकलाय नमः, ॐ सर्वलोचनाय नमः, ॐ धनस्थानाय नमः, ॐ करस्थारिणे नमः, ॐ ऊर्ध्वसंहननाय नमः, ॐ महते नमः, ॐ छत्राय नमः, ॐ सुच्छत्राय नमः, ॐ विख्यातलोकाय नमः, ॐ सर्वाश्रयाय क्रमाय नमः, ॐ मुण्डाय नमः, ॐ विरूपाय नमः, ॐ विकृताय नमः, ॐ दण्डिने नमः, ॐ कुण्डिने नमः, ॐ विकर्णवाय नमः, ॐ हर्यक्षाय नमः, ॐ ककुभाय नमः, ॐ वज्रिणे नमः, ॐ शतजिह्वाय नमः, ॐ सहस्रपादे सहस्रमूर्ध्ने नमः, ॐ देवेन्द्राय नमः, ॐ सर्वदेवमयाय नमः, ॐ गुरवे नमः, ॐ सहस्रबाहवे नमः, ॐ सर्वाङ्गाय नमः, ॐ शरण्याय नमः, ॐ सर्वतोपकृते नमः, ॐ पवित्राय नमः, ॐ जगन्मस्राय नमः, ॐ कनिष्ठाय नमः, ॐ कृष्णपिङ्गलाय नमः, ॐ ब्रह्मदण्डविनिर्मात्रे नमः, ॐ शतग्नीपाशक्तिमते नमः, ॐ पद्मगर्भाय नमः, ॐ महागर्भाय नमः, ॐ ब्रह्मगर्भाय नमः, ॐ जलोद्भवाय नमः, ॐ गभस्तये नमः, ॐ ब्रह्मकृते नमः, ॐ ब्रह्मिणे नमः, ॐ ब्राह्मणाय नमः, ॐ ब्रह्मविदे नमः, ॐ गतये नमः, ॐ अनन्तरूपाय नमः, ॐ नैकात्मने नमः, ॐ स्वयंभुवाय दिग्मतेजसे नमः, ॐ ऊर्ध्वगात्मने नमः, ॐ ऊर्ध्वशायिने नमः, ॐ अनन्तरूपाय नमः, ॐ वा पशुपतये नमः, ॐ मातरं हसे नमः, ॐ मनोजवाय नमः, ॐ चन्दनीने नमः, ॐ पद्मनादाग्राय नमः, ॐ सुरभ्युत्तरणाय नमः, ॐ नराय नमः, ॐ कर्णिकारमहासर्गिणे नमः, ॐ नीलमौलये नमः, ॐ पिनाकदत्ते नमः, ॐ उमापतये नमः, ॐ उमाकान्ताय नमः, ॐ जाह्नवीदत्ते नमः, ॐ माधवाय नमः, ॐ वराय वराहाय नमः, ॐ वरदाय नमः, ॐ वरेण्याय नमः, ॐ सुमहास्वनाय नमः, ॐ महाप्रसादाय नमः, ॐ गोपनाय नमः, ॐ वरेण्याय नमः, ॐ शत्रुघ्ने नमः, ॐ श्वेतपिङ्गलाय नमः, ॐ पीतात्मने नमः, ॐ परमात्मने नमः, ॐ प्रियतात्मने नमः, ॐ सर्वपार्श्वमुखाय नमः, ॐ प्रधानकृते नमः, ॐ प्रियक्षाय नमः, ॐ धर्मसाधरणाय वराय नमः, ॐ चराचरात्मने नमः, ॐ सूक्ष्मात्मने नमः, ॐ अमृताय गोविशेश्वराय नमः, ॐ साध्यर्षये नमः, ॐ आदित्याय वसवे नमः, ॐ विवस्वते सविताकृताय नमः, ॐ व्यासाय नमः, ॐ सुसंक्षेपाय विस्तराय सर्गाय नमः, ॐ पर्ययाय नराय नमः, ॐ ऋतवे नमः, ॐ संवत्सराय नमः, ॐ मासाय नमः, ॐ पक्षाय नमः, ॐ सन्ध्यासमापनाय नमः, ॐ कलाभ्यो नमः, ॐ काष्ठाभ्यो नमः, ॐ लवेभ्यो नमः, ॐ मातराभ्यो नमः, ॐ भूताक्षाक्षपाभ्यो नमः, ॐ विश्वक्षेत्राय नमः, ॐ शृणेभ्यो नमः, ॐ प्रजाबीजाय नमः, ॐ लिङ्गाय नमः, ॐ आद्याय निर्गमाय नमः, ॐ सते नमः, ॐ असते नमः, ॐ व्यक्ताय। नमः। ॐ अव्यक्ताय नमः। ॐ पित्रे नमः। ॐ मात्रे नमः। ॐ पितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्टपाय नमः। ॐ निर्वाणाय नमः। ॐ साधनाय नमः। ॐ ब्रह्मरूपाय नमः। ॐ परस्यै नमः। ॐ देवासुरविनिर्मात्रे नमः। ॐ देवासुरपरायणाय नमः। ॐ देवासुरगुरवे नमः। ॐ देवाय नमः। ॐ देवासुरनमस्कृताय नमः। ॐ देवासुरमहामात्राय नमः। ॐ देवासुरगणाश्रयाय नमः। ॐ देवासुरगणाध्यक्षाय नमः। ॐ देवासुरगणाग्रण्ये नमः। ॐ देवासुरवरप्रदाय नमः। ॐ देवासुरमहेश्वराय नमः। ॐ देवासुरेश्वराय नमः। ॐ देवादिदेवाय नमः। ॐ देवर्षये नमः। ॐ विश्वस्मै नमः। ॐ सर्वदेवमयाय नमः। ॐ अचित्याय नमः। ॐ देवतात्मने नमः। ॐ आत्मसम्भवाय नमः। ॐ उद्भिदे नमः। ॐ त्रिविक्रमाय नमः। ॐ ज्योतिर्मयाय नमः। ॐ वैद्याय नमः। ॐ निरजसे नमः। ॐ अमराय नमः। ॐ ईज्ञाय नमः। ॐ अस्तीश्वराय नमः। ॐ व्याघ्राय नमः। ॐ देवसिंहाय नमः। ॐ नगर्षभाय नमः। ॐ विबुधाय नमः। ॐ अग्रवराय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वदेवाय नमः। ॐ तपोमयाय नमः। ॐ सुयुक्ताय नमः। ॐ शोभनाय नमः। ॐ वज्रिणे नमः। ॐ प्रासादाम्बकवाय नमः। ॐ अव्ययाय नमः। ॐ गुहाय नमः। ॐ कान्ताय नमः। ॐ निजगाय सर्गाय नमः। ॐ पवित्राय नमः। ॐ सर्वपावनाय नमः। ॐ शृङ्गिणे नमः। ॐ शृङ्गप्रियाय नमः। ॐ उग्रवे नमः। ॐ राजराजाय नमः। ॐ निरामयाय नमः। ॐ अभिरामाय नमः। ॐ सुरगणाय नमः। ॐ विरामाय नमः। ॐ सर्वसाधनाय नमः। ॐ निराकाक्षाय नमः। ॐ विश्वदेवाय नमः। ॐ हरिणाय नमः। ॐ ब्रह्मव्रजसे नमः। ॐ स्थावराणां पतये नमः। ॐ नियमेन्द्रियवर्धनाय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धभूतार्थाय नमः। ॐ अचिन्त्याय नमः। ॐ सत्यव्रताय नमः। ॐ शुचये नमः। ॐ व्रताधिपाय नमः। ॐ परस्मै नमः। ॐ ब्रह्मणे नमः। ॐ भक्तानां परमायैकसये नमः। ॐ विमुक्ताय नमः। ॐ मुक्ततेजसे नमः। ॐ श्रीमते नमः। ॐ श्रीवरधनाय नमः। ॐ जगते नमः। आत्मा विजाने सहस्रा ब्रह्म शरीरं विहार पूजा से विषयोपभोगरचना निद्रा समाधिस्थितिः संसार पदयो प्रदक्षिण विधे स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधना शम्भो तवाराधना शम्भो तवाराधना। ॐ सोदास्ते सोमनाथं च श्रीशैलेमल्लिकार्जुना महाकाल ओंकारममलेश्वर परञ्जावेद्यनाथं च डाकिन्या भीमशङ्करं सेतुवन्दे रामेशं नागेशं तारुकावने पारमणस्यां विश्वेशं ब्रह्मं गौतमीपते हिमालये केदारं कृष्णेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायंप्रातपठे नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति स्मरणेन विनश्यति स्मरणेन विनश्यति। नमामि निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं निराकारमोङ्कारमूलं तुरीयं गिराज्ञानभूतितमीशं निरेशं करालं महाकालकालं कृपालं। गुणागार संसार पारं नतोऽहं तुषारादि सन्नास गौराङ्ग मनोभूत कोटि शरीर सुरन्मौलि कल्लोलिनी चारु गङ्गारसभार भारेन्दु गण्डे भुजङ्ग चरकुण्डलं ऋतुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दया मृगादीश सर्वं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रसन्नं प्रकृष्टं प्रसन्नं प्रदेशमखण्डमजं भानुकोटिप्रकाशं दयाशूलहिरमूलकं शूलपाणिं भजेऽहं भवानीपतिं भावगम्यं कपालीकल्याणकल्पान्तकारि सदासज्जनानन्ददातापुरारि श्रीरानन्द बन्धुमोहापाहारि प्रसीद प्रसीद प्रभो मन्मथारि भजन्ति लोके परेमाराणां नतावन्तु संशान्ति सन्तापयाम प्रसीद प्रभु सर्वभूताधिवासा भजानामि योगं पूजानतोऽहं सदा सर्वदा सम्भुभ्य जरा जन्म दुःखोगतासत्यान प्रभु माहि आपन्नमामि च शम्भो नमामि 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 च नमामि च शम्भो